देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः नित्यशिष्यसम्पूर्णः पीडां हरतु मे गुरुः।